శ్రీ విష్ణు రూపాయ నమశివాయ అందరికీ నమస్కారం అరుణగిరి స్పిరిచువల్ లైఫ్కి స్వాగతం మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే ఇలాంటి మరెన్నో మంచి మంచి వీడియోస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ ఛానల్ని ముందుకు తీసుకెళ్తారని ప్రార్థిస్తున్నాము एकाक्षरं ह्येकदन्तम् एकं ब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णम् कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं ओमधूमप्रियं देवं नमामि ऋणमुक्तये फाळनेत्रं फाळचन्द्रम् शाङ्कुशधरं विभुं सामरालङ्कृतं देवं नमामि ऋणमुक्तयेम् इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पटे नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति ऋणविमोचनमहागणपतिस्तोत्रम्